ॐ श्रीगणेशाय नमः। श्रीसरस्वती स्तोत्रम्। बृहस्पतिर्वाच सरस्वती नमस्यामि चेतनां हृदि संस्थितां कण्ठस्थां पद्मयोनिं त्वां ह्रीङ्कारां सुप्रियां सदा मतेदां वरदां चैव सर्वकामफलप्रदां केशवस्य प्रियां देवीं वीणाहस्तां वरप्रदां मन्तप्रियां सदा हृद्वां कुमते ध्वंसकारिणीं स्वप्रकाशां निरालम्बामज्ञानतिमिरापहां मोक्षप्रियां शुभां नित्यां शुभगां शोभनप्रियां पद्मोपविष्टां कुण्डलिनीं शुक्लवस्त्रां मनोहराम् आदित्यमण्डलिनीनां प्रणमामि जनप्रियां ज्ञानाकारां जगद्द्वीपां भक्तविघ्नविनाशिनीम् इति सत्यं स्तुता देवी वागीशेन महात्मना आत्मानं दर्शयामाश शरदिन्दुसमप्रभां श्रीसरस्वत्युवाच वरं वृणीष्व भद्रं त्वं यत्ते मनसि वर्तते बृहस्पतिर्वाच प्रसन्ना यदि मे देवी परं ज्ञानं प्रयच्छ मे श्रीसरस्वत्युवाच दत्तं ते निर्मलं ज्ञानं कुमते ध्वंसकारकं स्तोत्रेणानेन मां भक्त्या ये स्तुवन्ति सदा नरः लभन्ते परमं ज्ञानं मम तुल्यपराक्रमाः कवित्वं मत्प्रसादेन प्राप्नुवन्ति मनोगतं त्रिसन्ध्यं प्रयतो भूत्वा यस्त्वं पठते नरः तस्य कण्ठे सदा वासं करिष्यामि न संशयः सरस्वती नमस्यामि चेतनां हृदि संस्थितां कण्ठस्थां पद्मयोनिं त्वां ह्रीङ्कारां सुप्रियां सदा मतेदां वरदां चैव सर्वकामफलप्रदां केशवस्य प्रियां देवीं वीणाहस्तां वरप्रदां मन्तप्रियां सदा हृद्वां कुमते ध्वंसकारिणीं स्वप्रकाशां निरालम्बामज्ञानतिमिरापहां मोक्षप्रियां शुभां नित्यां शुभगां शोभनप्रियां पद्मोपविष्टां कुण्डलिनीं शुक्लवस्त्रां मनोहराम् आदित्यमण्डलिनीनां प्रणमामि जनप्रियां ज्ञानाकारां जगद्द्वीपां भक्तविघ्नविनाशिनीम् इति सत्यं स्तुता देवी वागीशेन महात्मना आत्मानं दर्शयामाश शरदिन्दुसमप्रभां श्रीसरस्वत्युवाच वरं वृणीष्व भद्रं त्वं यत्ते मनसि वर्तते बृहस्पतिर्वाच प्रसन्ना यदि मे देवी परं ज्ञानं प्रयच्छ मे श्रीसरस्वत्युवाच दत्तं ते निर्मलं ज्ञानं कुमते ध्वंसकारकं स्तोत्रेणानेन मां भक्त्या ये स्तुवन्ति सदा नरः लभन्ते परमं ज्ञानं मम तुल्यपराक्रमाः कवित्वं मत्प्रसादेन प्राप्नुवन्ति मनोगतं त्रिसन्ध्यं प्रयतो भूत्वा यस्त्वं पठते नरः तस्य कण्ठे सदा वासं करिष्यामि न संशयः सरस्वती नमस्यामि चेतनां हृदि संस्थितां कण्ठस्थां पद्मयोनिं त्वां ह्रीङ्कारां सुप्रियां सदा
मतीदां वरदां चैव सर्वकामफलप्रदां केशवस्य प्रियां देवीं वीणाहस्तां वरप्रदां मन्तप्रियां सदा हृद्वां कुमते ध्वंसकारिणीं स्वप्रकाशां निरालम्बामज्ञानतिमिरापहां मोक्षप्रियां शुभां नित्यां शुभगां शोभनप्रियां पद्मोपविष्टां कुण्डलिनीं शुक्लवस्त्रां मनोहराम् आदित्यमण्डलिनीनां प्रणमामि जनप्रियां ज्ञानाकारां जगद्द्वीपां भक्तविघ्नविनाशिनीम् इति सत्यं स्तुता देवी वागीशेन महात्मना आत्मानं दर्शयामाश शरदिन्दुसमप्रभां श्रीसरस्वत्युवाच वरं वृणीष्व भद्रं त्वं यत्ते मनसि वर्तते बृहस्पतिर्वाच प्रसन्ना यदि मे देवी परं ज्ञानं प्रयच्छ मे श्रीसरस्वत्युवाच दत्तं ते निर्मलं ज्ञानं कुमते ध्वंसकारकं स्तोत्रेणानेन मां भक्त्या ये स्तुवन्ति सदा नरः लभन्ते परमं ज्ञानं मम तुल्यपराक्रमाः कवित्वं मत्प्रसादेन प्राप्नुवन्ति मनोगतं त्रिसन्ध्यं प्रयतो भूत्वा यस्त्वं पठते नरः तस्य कंठे सदा वासं करिष्यामि न संशयः सरस्वती नमस्यामि चेतनां हृदि संस्थितां कंठस्थां पद्मयोनिं त्वां ह्रीङ्कारां सुप्रियां सदा मतीदां वरदां चैव सर्वकामफलप्रदां केशवस्य प्रियां देवीं वीणाहस्तां वरप्रदां मन्तप्रियां सदा हृद्वां कुमते ध्वंसकारिणीं स्वप्रकाशां निरालम्बामज्ञानतिमिरापहां मोक्षप्रियां शुभां नित्यां शुभगां शोभनप्रियां पद्मोपविष्टां कुण्डलिनीं शुक्लवस्त्रां मनोहराम् आदित्यमण्डलिनीनां प्रणमामि जनप्रियां ज्ञानाकारां जगद्द्वीपां भक्तविघ्नविनाशिनीम् इति सत्यं स्तुता देवी वागीशेन महात्मना आत्मानं दर्शयामाश शरदिन्दुसमप्रभां श्रीसरस्वत्युवाच वरं वृणीष्व भद्रं त्वं यत्ते मनसि वर्तते बृहस्पतिर्वाच प्रसन्ना यदि मे देवी परं ज्ञानं प्रयच्छ मे श्रीसरस्वत्युवाच दत्तं ते निर्मलं ज्ञानं कुमते ध्वंसकारकं स्तोत्रेणानेन मां भक्त्या ये स्तुवन्ति सदा नरः लभन्ते परमं ज्ञानं मम तुल्यपराक्रमाः कवित्वं मत्प्रसादेन प्राप्नुवन्ति मनोगतं त्रिसन्ध्यं प्रयतो भूत्वा यस्त्वं पठते नरः तस्य कंठे सदा वासं करिष्यामि न संशयः सरस्वती नमस्यामि चेतनां हृदि संस्थितां कंठस्थां पद्मयोनिं त्वां ह्रीङ्कारां सुप्रियां सदा मतीदां वरदां चैव सर्वकामफलप्रदां केशवस्य प्रियां देवीं वीणाहस्तां वरप्रदां मन्तप्रियां सदा हृद्वां कुमते ध्वंसकारिणीं स्वप्रकाशां निरालम्बा
मज्ञानतिमिरापहां मोक्षप्रियां शुभां नित्यां शुभगां शोभनप्रियां पद्मोपविष्टां कुण्डलिनीं शुक्लवस्त्रां मनोहराम् आदित्यमण्डलिनीनां प्रणमामि जनप्रियां ज्ञानाकारां जगद्द्वीपां भक्तविघ्नविनाशिनीम् इति सत्यं स्तुता देवी वागीशेन महात्मना आत्मानं दर्शयामाश शरदिन्दुसमप्रभां श्रीसरस्वत्युवाच वरं वृणीष्व भद्रं त्वं यत्ते मनसि वर्तते बृहस्पतिर्वाच प्रसन्ना यदि मे देवी परं ज्ञानं प्रयच्छ मे श्रीसरस्वत्युवाच दत्तं ते निर्मलं ज्ञानं कुमते ध्वंसकारकं स्तोत्रेणानेन मां भक्त्या ये स्तुवन्ति सदा नरः लभन्ते परमं ज्ञानं मम तुल्यपराक्रमाः कवित्वं मत्प्रसादेन प्राप्नुवन्ति मनोगतं त्रिसन्ध्यं प्रयतो भूत्वा यस्त्वं पठते नरः तस्य कण्ठे सदा वासं करिष्यामि न संशयः सरस्वती नमस्यामि चेतनां हृदि संस्थितां कण्ठस्थां पद्मयोनिं त्वां ह्रीङ्कारां सुप्रियां सदा मतेदां वरदां चैव सर्वकामफलप्रदां केशवस्य प्रियां देवीं वीणाहस्तां वरप्रदां मन्तप्रियां सदा हृद्वां कुमते ध्वंसकारिणीं स्वप्रकाशां निरालम्बा मज्ञानतिमिरापहां मोक्षप्रियां शुभां नित्यां शुभगां शोभनप्रियां पद्मोपविष्टां कुण्डलिनीं शुक्लवस्त्रां मनोहराम् आदित्यमण्डलिनीनां प्रणमामि जनप्रियां ज्ञानाकारां जगद्द्वीपां भक्तविघ्नविनाशिनीम् इति सत्यं स्तुता देवी वागीशेन महात्मना आत्मानं दर्शयामाश शरदिन्दुसमप्रभां श्रीसरस्वत्युवाच वरं वृणीष्व भद्रं त्वं यत्ते मनसि वर्तते बृहस्पतिर्वाच प्रसन्ना यदि मे देवी परं ज्ञानं प्रयच्छ मे श्रीसरस्वत्युवाच दत्तं ते निर्मलं ज्ञानं कुमते ध्वंसकारकं स्तोत्रेणानेन मां भक्त्या ये स्तुवन्ति सदा नरः लभन्ते परमं ज्ञानं मम तुल्यपराक्रमाः कवित्वं मत्प्रसादेन प्राप्नुवन्ति मनोगतं त्रिसन्ध्यं प्रयतो भूत्वा यस्त्वं पठते नरः तस्य कण्ठे सदा वासं करिष्यामि न संशयः सरस्वती नमस्यामि चेतनां हृदि संस्थितां कण्ठस्थां पद्मयोनिं त्वां ह्रीङ्कारां सुप्रियां सदा मतेदां वरदां चैव सर्वकामफलप्रदां केशवस्य प्रियां देवीं वीणाहस्तां वरप्रदां मन्तप्रियां सदा हृद्वां कुमते ध्वंसकारिणीं स्वप्रकाशां निरालम्बा मज्ञानतिमिरापहां मोक्षप्रियां शुभां नित्यां शुभगां शोभनप्रियां पद्मोपविष्टां कुण्डलिनीं शुक्लवस्त्रां मनोहराम् आदित्यमण्डलिनीनां प्रणमामि जनप्रियां
ज्ञानाकारां जगद्द्वीपां भक्तविघ्नविनाशिनीम् इति सत्यं स्तुता देवी वागीशेन महात्मना आत्मानं दर्शयामाश शरदिन्दुसमप्रभां श्रीसरस्वत्युवाच वरं वृणीष्व भद्रं त्वं यत्ते मनसि वर्तते बृहस्पतिर्वाच प्रसन्ना यदि मे देवी परं ज्ञानं प्रयच्छ मे श्रीसरस्वत्युवाच दत्तं ते निर्मलं ज्ञानं कुमते ध्वंसकारकं स्तोत्रेणानेन मां भक्त्या ये स्तुवन्ति सदा नरः लभन्ते परमं ज्ञानं मम तुल्यपराक्रमाः कवित्वं मत्प्रसादेन प्राप्नुवन्ति मनोगतं त्रिसन्ध्यं प्रयतो भूत्वा यस्त्वं पठते नरः तस्य कंठे सदा वासं करिष्यामि न संशयः सरस्वती नमस्यामि चेतनां हृदि संस्थितां कंठस्थां पद्मयोनिं त्वां ह्रीङ्कारां सुप्रियां सदा मतेदां वरदां चैव सर्वकामफलप्रदां केशवस्य प्रियां देवीं वीणाहस्तां वरप्रदां मन्तप्रियां सदा हृद्वां कुमते ध्वंसकारिणीं स्वप्रकाशां निरालम्बामज्ञानतिमिरापहां मोक्षप्रियां शुभां नित्यां शुभगां शोभनप्रियां पद्मोपविष्टां कुण्डलिनीं शुक्लवस्त्रां मनोहराम् आदित्यमण्डलिनीनां प्रणमामि जनप्रियां ज्ञानाकारां जगद्द्वीपां भक्तविघ्नविनाशिनीम् इति सत्यं स्तुता देवी वागीशेन महात्मना आत्मानं दर्शयामाश शरदिन्दुसमप्रभां श्रीसरस्वत्युवाच वरं वृणीष्व भद्रं त्वं यत्ते मनसि वर्तते बृहस्पतिर्वाच प्रसन्ना यदि मे देवी परं ज्ञानं प्रयच्छ मे श्रीसरस्वत्युवाच दत्तं ते निर्मलं ज्ञानं कुमते ध्वंसकारकं स्तोत्रेणानेन मां भक्त्या ये स्तुवन्ति सदा नरः लभन्ते परमं ज्ञानं मम तुल्यपराक्रमाः कवित्वं मत्प्रसादेन प्राप्नुवन्ति मनोगतं त्रिसन्ध्यं प्रयतो भूत्वा यस्त्वं पठते नरः तस्य कंठे सदा वासं करिष्यामि न संशयः।